राज्यसभायाम् ऊनविंशत्यधिक-द्विसहस्रतमाब्दीकं मोटरयान संशोधन विधेयकम् अभूत् पारितम्। केन्द्रीय मार्ग परिवहन मंत्री नितिन गडकरी प्रावोचत् यत् विधेयकद्वारा यातायात नियमोल्लङ्घनकर्तृषु स्यात् भयोद्भवः। लोकसभायाम् अन्ताराज्यीय नदी जल विवाद संशोधन विधेयकमपि जातं पारितम्। प्रधानमन्त्रिणा प्रगति इत्याख्या समन्वितस्य 30 संख्याक समुपवेशनस्य विहिता अध्यक्षता। आयुष्मान भारत, सुगम्य भारत इत्यादीनां प्रमुख योजनानां प्रगतिस्तेन समीक्षितात्र। जल संरक्षण विषये सर्वेभ्यः आवास व्यवस्था विषये च विशेषतोवधानं प्रदातुं प्रधानमन्त्रिणा अध्यर्थितं प्रतिराज्यम्। केन्द्रीय मंत्रिमण्डलेन ऊनविंशत्यधिक-द्विसहस्रतमाब्दीकं जम्मू कश्मीरारक्षणपरं द्वितीय संशोधनात्मकं विधेयकम् अभ्युपगतम्। विधेयकेनानेन आर्थिकरूपेण पश्चवर्तिनः जनाः शैक्षणिक संस्थानेषु लोकनियोजनादिषु च 10% आरक्षणसौविध्येन भविष्यन्ति लाभान्विताः। राष्ट्रपतिना रामनाथ कोविंदेन गाम्बिया देशस्य राष्ट्रिया संसत् संबोधिता। तेन प्रोक्तं देशद्वयेन सम्मिल्य दीर्घकालिकं लक्ष्यमाप्तुं प्रयत्यमिति। एतदतिरिच्य गाम्बिया देशे भारतीयं समुदायमपि सम्बोध्य राष्ट्रपतिना परामृष्टं यत् प्रत्येकमपि भारतवंशीयः स्वमूलं सुदृढं विदध्यात् इति। संयुक्त राज्य अमेरिकीय केन्द्रीय बैंक द्वारा 8अधिक-द्विसहस्रतमाब्दात् पश्चात् प्रथमं ऋण प्रदान प्रतिशतं न्यूनीकृतम्। एतदध्यक्षेण जीरोम पावेल इत्येतेन वैश्विकार्थिक व्यवस्थां निभाल्य एवं विहितम् इति संकेतितम्। क्रीडावृत्तेषु तावत् इंग्लैंड ऑस्ट्रेलिया इत्यनयोर्मध्ये अद्य क्रीड्यमानेन एशेज सीरीज इत्यस्य प्रथमनिकषद्वन्द्वेन सहैव आईसीसी वर्ल्ड टेस्ट चैंपियनशिप इत्यस्य स्यात् समारम्भः। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ विस्तृतीकृताः वार्ताः। देशे मार्गीय दुर्घटनासु न्यूनतापादनार्थं गतदिने मार्गसुरक्षार्थं कठोरप्रावधान्वितम् 19अधिक-द्विसहस्रतमवर्षीयं मोटरयान संशोधन विधेयकं राज्यसभया अनुमोदितम्। चर्चायाः अनन्तरं विधेयकमिदं 13 मतानि विरुध्य 800 मतैः राज्यसभया अभ्युपगतम्। विधेयकेऽस्मिन् मार्गसुरक्षा विषये कठोरप्रावधानं विहितमस्ति। विधेयकेऽस्मिन् केन्द्रप्रशासनाय मोटरवाहन दुर्घटनाकोषस्य स्थापनार्थं प्रावधानं विहितं वर्तते, यद्धि भारते मार्गोपभोक्तॄणां कृते अनिवार्यरूपेण आगोपसुरक्षां प्रदास्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना समुद्घुष्टं यत् केन्द्रप्रशासनस्य वर्तते यं विशेषप्रयासः यत् 22अधिक-द्विसहस्रतमाब्दं यावत् एकैकोऽपि कुटुम्बः स्वीयं गृहं समाप्नुयात् इति। प्रधानमन्त्रिणा स्वीयद्वितीय शासनकालस्य प्रथमे प्रगतिपरे समुपवेशने अधिकारिणः निर्दिष्टाः यत् ते अधः लक्ष्यं पूरयितुं सम्बद्धाः सर्वाः बाधाः अपाकर्तुं च भवेयुः तत्पराः इति। तेन नगरीयावासयोजना, आयुष्मान भारत इत्याख्यानां योजनानां समीक्षणं विधाय तासां कार्यान्वयनं यथासुकरं स्यात् तथा कर्तुं सम्बद्धं दलं परामृष्टम्। सुगम्य भारताभियानं समीक्षमाणेन प्रधानमन्त्रिणा प्रौद्योगिकीम् अधिकाधिकां प्रयोक्तुमपि निर्दिष्टम्, येन दिव्यांगजनाः सार्वजनिकभवनेषु सुगमरीत्या प्रवेष्टुं भवेयुः शक्ताः। एतोतिरिक्तं जलशक्तेः महत्त्वं सुविशद्य जलं संरक्षितुमपि विशेषतो वर्तते वधानावश्यकता इति प्रधानमन्त्रिणा प्रख्यापितम्। निर्धारितावधौ नदी जल समाश्रितान् विवादान् निराकर्तुं महत्वपूर्णम् अन्ताराज्यीय नदी जल विवाद संशोधन विधेयकं ह्यः गभीरचर्चायाः पश्चात् लोकसभायां पारितमभूत्। संशोधनात्मके विधेयकेऽस्मिन् सर्वेषामपि अन्ताराज्यीय नदी जल विवादानां समुपशमनाय एकलं स्थायिनं च अभिकरणविशेषं निर्मातुं विद्यते एकः प्रस्तावविशेषः। अनेन पृथक् पृथक् नदी जल विवाद विषयाणां सहैवोपशमनं समर्थेनैकैनैव अभिकरणेन साम्प्रतं विधास्यते। स्थायिनि अभिकरणेऽस्मिन् अध्यक्षम् उपाध्यक्षं च समेत्य 6 सदस्याः सन्ति विनिर्धारिताः। राज्यसभायां तावत् स्वच्छ गंगा विषयम् आश्रित्यापि अल्पकालिकी चर्चा सञ्जाता। चर्चायां गंगां स्वच्छतरां सुगम्यां च विधातुं सांसदैः स्वविचाराः सम्प्रस्तुताः। अवधातव्यमिदं यत् संसत्सत्रेऽस्मिन् ये दशाध्यादेशाः आसन् आनीताः तेषां स्थाने समानि एव विधेयकानि सदनद्वये सर्वतः अभ्युपगतानि वर्तन्ते।
केन्द्रीय मन्त्रिमण्डलेन जम्मूकश्मीरे शिक्षाक्षेत्रे अथ च वृत्त्यवसरेषु आर्थिकरूपेण दुर्बलवर्गेभ्यः %10 आरक्षणं प्रदातुम् 19,200 वार्षिकं जम्मूकश्मीरारक्षण द्वितीय संशोधनविधेयकम् अनुमोदितम्। अनेन निर्णयेन येषां जनानां वार्षिकायः 8 लक्षरूप्यकतो न्यूनः वर्तते ते पश्चवर्तिजनाः अस्य आरक्षणस्य लाभम् अधिगन्तुम् अर्हिष्यन्ति। सममेव प्रवर्तमान वित्तवर्षार्थं पोषकतत्त्वाधारितयोः फास्फेट पोटाश युतयोः उर्वरकयोः अनुदानार्थमपि अभिस्वीकृतम्। सर्वोच्चन्यायालयस्य न्यायाधीशानां संख्यायां %10 वृद्धिसम्बद्धः प्रस्तावोऽपि मन्त्रिमण्डलेन अनुमोदितः। उन्नाववासिन्याः दुष्कृत्य पीडितायाः मार्गीय दुर्घटना प्रकरणम् अभियोगदृष्ट्या सर्वतः समीक्ष्य केन्द्रीयान्वीक्षणाभिकरणं पूर्णतः कार्यतत्परमस्ति संवृत्तम्। अभिकरणस्यास्य सदस्यत्रयात्मकं दलं रायबरेल्यां तत्स्थलं सम्प्राप्तवत् यत्र प्रोक्ता दुर्घटनासीत् जाता। अस्याः दुर्घटनायाः पश्चात् सर्वप्रथमं तत्स्थले आगतैः आरक्ष्यधिकारिभिः सहैव केन्द्रीयान्वीक्षणाभिकरणस्य दलेनैतेन विशेषतो विहिता परिपृच्छापरा वार्ता। उच्चतमन्यायालयेन तावत् उत्तरप्रदेशप्रशासनम् अस्ति निर्दिष्टं यत् तत् दुष्कर्मपीडितया सम्बद्धस्यास्य दुर्घटनावृत्तस्य यथातथ्यं विवरणं प्रस्तुतीकुर्यात् इति। गाम्बिया यात्रानिरतेन राष्ट्रपतिना रामनाथ कोविंदेन तत्रत्या राष्ट्रिया सभा संबोधिता। गाम्बिया देशेन सह भारतस्य पारम्परिकसम्बन्धानां संवर्धनार्थं स्वीय प्रतिबद्धता विषये अथ च तद्देशस्य विकासाय योगदानविषये राष्ट्रपतिना रामनाथ कोविंदेन प्रतिपादितम्। The Gambia are not only young nations, but they are also blessed with a young demography. Fostering enterprise and entrepreneurship is seminal for our development. We have been privileged to partner the Gambia in this area. The Vocational Training Center established at the Gambian Chamber of Commerce and Industry and an incubation center at the Gambian Technical Training Institute with our assistance have been bearing appreciable results. Ladies and gentlemen, I mentioned in the beginning that this edifice is a shining symbol of our close ties. If you look at it with a detailed eye, it will also point to the future of our partnership, of technology collaboration, of leapfrogging development, of smart solutions, and of sustainability. इतः पूर्वं स्वीय यात्रायाः प्रथमे दिवसे राष्ट्रपतेः कोविन्दस्य गाम्बिया देशस्य राष्ट्रपतेः अदमा वोरो वर्यस्य च मध्ये वेञ्जुलनगरे प्रतिनिधिमण्डलस्तरीया वार्ता अनुष्ठिता। सम्भाषणस्यानन्तरं भारत-गाम्बिया देशयोर्मध्ये अन्ताराष्ट्रिय सोलर अलायन्स होमियोपैथी चिकित्सा क्षेत्रेषु सन्धिपत्राणि हस्ताक्षरितानि। कौशलविकासाय अथ च कुटीरोद्योगानां प्रोत्साहनार्थं भारतं गाम्बिया देशाय $5 लाख मुद्रात्मकं साहाय्यं प्रदास्यति। राष्ट्रपतिना रामनाथ कोविंदेन प्रोक्तं यत् अवसरेऽस्मिन् वैश्विकस्थानीयविषयेषु सम्भाषणं जातम्। स्थैर्यार्थं विकासाय च राष्ट्रपतिना कोविंदेन गाम्बिया राष्ट्रपतिः प्रशंसितः। केन्द्रीय सूचना प्रसारण मंत्री प्रकाश जावडेकरः दिल्ल्यां प्रकाशन विभागस्य आन्तर्जालिक परियोजनाः समारब्धवान्। अत्र यासां परियोजनानां शुभारम्भोऽस्ति जातः तेषु डिजिटल DPD अथ रोजगार समाचार इत्यस्य आन्तर्जालिकं संस्करणं, सत्याग्रह गीता इत्यस्य आन्तर्जालिकं पुस्तकम् इत्येताः परियोजनाः समाविष्टाः सन्ति। इह अवसरे प्रकाश जावडेकरेण प्रोक्तं यत् पठनपरो व्यवहारोऽस्माभिः प्रवर्धनीयः इति। प्रधानमंत्री जी ने मन की बात में किताबों का महत्व भी बताया। एक तरह से वो वाचन की संस्कृति को पुनरुज्जीवित करना चाहते हैं। हर सप्ताह एक बार मिलना और हर बार कोई जिसने अच्छा किताब पढ़ा है वो एक व्यक्ति उस किताब के बारे में बताएगा और बताकर
इस तरह के पढ़ने वालों के क्लब्स ये होने की जरूरत है। इंग्लैंड ऑस्ट्रेलिया दलयोर्मध्ये समायोज्यमानायाः एषेड् स्पर्धामालिकायाः प्रथमा स्पर्धा अद्य बर्मिंघम नगरे समायोजयिष्यते। नातिचिरमेव विश्वचषकस्पर्धा विजेत्रा इंग्लैंड दलेन ऐषमः स्पर्धाशृङ्खलेयं स्वायत्तीकरिष्यते इत्यनुमीयते। एषेड् स्पर्धामालिकायाः प्रथमस्पर्धया सह ICC वर्ल्ड टेस्ट चैंपियनशिप इत्यस्याः स्पर्धायाः शुभारम्भो भविष्यति। इंग्लैंड ऑस्ट्रेलिया दलयोर्मध्ये अद्य एषेड् स्पर्धामालिकायाः आरम्भस्य अनन्तरं बहुप्रतीक्षितायाः ICC टेस्ट चैंपियनशिप इत्यस्य प्रथमसंस्करणस्य शुभारम्भः भविष्यति। स्पर्धामालिकेयं 2021-2020 जून मासं यावत् प्रचलिष्यति। अस्यां स्पर्धाशृङ्खलायां मानाङ्कने नवमस्थानपर्यन्तं स्थानभाग् देशेभ्यः स्थानं प्रदत्तमस्ति। वर्ल्ड चैंपियनशिप स्पर्धामालिकायां 6 दलानि स्पर्धिष्यन्ते। सर्वाधिकाङ्कार्जकयोः द्वयोः दलयोर्मध्ये निर्णायकस्पर्धा पश्चात् समायोजयिष्यते। वार्तासंस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताः पुनरादाय समुपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्। Department of